नमस्ते प्रियप्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 38तमः श्लोकः अहमत्र पठामि। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। अथ श्लोकस्य पदच्छेदः। न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तद् स्वयं योगसंसिद्धः कालेन आत्मनि विन्दति। अतः श्लोकस्य अन्वयः इह ज्ञानेन सदृशं पवित्रं न विद्यते हि कालेन योगसंसिद्धः तद् आत्मनि स्वयं विन्दति। अतः श्लोकस्य सारांशश्च ज्ञानवद् तुल्यं परिशुद्धं च अस्मिन् लोके नास्ति। योगसिद्ध्यर्थम् आवश्यकं ज्ञानम् अभ्यासश्च गुरुपदिष्ठेन मार्गेण नरः हर्षविषादान् विजित्य यथाकालं प्राप्ते सति विशुद्धज्ञानं स्वयमेव प्राप्नोति इति श्लोकस्य सारांशः। धन्यवादः।